सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। दशकं 15 कपिल उपदेशः। मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्तात् अमृतकृतुपरुन्दे भक्तियोगस्तु शक्तिं महदनुकमलप्या भक्तिरेवात्र साध्या कपिलतनुरुदित्वं देवहूद्यैन्यकादिः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान् अभिहृतपितसाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्याः कपिलतनुरितित्वं देवहूद्यैन्यकादिः प्रकृतिगतगुणौकैः नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजनतत्त्वा लोचनैः साप्यपेयात् कपिलतनुरुदित्वं देवहूद्यैन्यकादिः विमलमतिरुपातैः आसनात्यैर्मदङ्गं गरुडसमतिरूढं दिव्यपूषायुधाङ्गं
रुचितुलिततमालं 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 शीलयेतानुवेलं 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 कपिलतनुरुदित्वं कपिलतनुरितित्वं कपिलतनुरितित्वं देवहूद्यैन्यघादीः देवहूद्यैन्यकादिः देवहूद्यैनकादिः मम गुणगणलीला मम गुणगणलीला मम गुणगणलीला कर्णनै कीर्तनाद्यैः कर्णनै कीर्तनाद्यैः कर्णनै कीर्तनाद्यैः मयि सुरसरितोघ मयि सुरसरिदोग मयि सुरसरिदोग प्रख्यचित्तानुवृत्तिः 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 भवति परमभक्तिः भवति परमभक्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री सा हि मृत्योर्विजेत्री सा हि मृत्योर्विजेत्री कपिलतनुरिदित्वं कपिलतनुरिदित्वं कपिलतनुरितित्वं देवहूद्यैन्यकादिः देवहूद्यैन्यगादिः देवहूद्यैन्यगादिः अहह बहुलहिंसा अहह बहुलहिंसा अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं सञ्चितार्थैः कुटुम्बं सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् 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 श्रीजितो बाललाली श्रीजितो बाललाली श्रीजितो बाललाली विशति हि गृहसक्तो विशति हि गृहसक्तो विशति हि गृहसक्तो यातनां मय्यभक्तः यातनां मय्यभक्तः यातनां मय्यभक्तः कपिलतनुरुदित्वं कपिलतनुरितित्वं कपिलतनुरितित्वं देवहूद्यैन्यकादिः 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 युवति जठरखिन्नो युवति जठरखिन्नो युवति जठरखिन्नो जातबोधोऽप्यकाण्ठे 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 प्रसवगलितबोधः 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 पीठयोल्लङ्घ्य बाल्यम् बीटयोल्लङ्घ्य बाल्यं बीटयोल्लङ्घ्य बाल्यं पुनरपि पदमुह्यत् पुनरपि पदमुह्यत् पुनरपि पदमुह्यत् पुनरपि पदमुह्यद्येव पुनरपि पदमुह्यत्येव तारुण्यकाले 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 कपिलतनुरुदित्वं कपिलतनुरितित्वं कपिलतनुरितित्वं देवहूद्यैन्यकादिः देवहूद्यैन्यकादिः
देवहूत्यै न्यगातिः पितृसुरगणयाजी पितृसुरगणयाजी धार्मिको यो गृहस्थः धार्मिको यो गृहस्थः स च निपतति काले स च निपतति काले दक्षिणात्वोपगामी दक्षिणात्वोपगामी मयि निहितमकामम् मयि निहितमकामम् कर्मधूदक्पदार्थम् कर्मदूदक्पदार्थम् कपिलतनुरिति त्वम् देवहूत्यै न्यगादिः इति सुवदितवेद्याम् देवहे देवहूतिम् कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीश्याम् परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तत्विदूयामयान्मे गुरुपवनपुरेश त्वय्युपादस्वभक्तिं श्रीहरये नमः